पाणिभ्यामलिपूर्णरत्नशतकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिकाम् अरुणां करुणां तरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अनिमादिविरावृतां मयूखैर्यहमित्येव विभावये भवानीं ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रवस्सां करकलितलसद्येम पद्माम्बराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीं सकुङ्कुमविलेपनामैस्तुचुम्बिकस्तोरिकां समन्दहासितीक्ष्णां शशरचापपाशाङ्कुशाम् अशेषजनमोहिनीमरुणमाल्यभूषोज्ज्वलां जपाकुसुमभासुरा भगवती हरिवल्लभी मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं दिग्धस्तिभिकनकुकुम्भमुखावस्पृष्टा सर्वाङ्गिनी विमलचारुजलप्लुताङ्गी प्रातर्नमामि जगतां जननी अशेष लोकाधिराजगृहिणी अमृताब्धिपुत्रीं कमले कमलाक्षवल्लभी त्वं तरुणापूरतरङ्गितैरपाङ्गै अवयामामकिञ्चनानां प्रथमं पात्रमकृत्रिमन्दयायाः स्तुवन्ति स्तुतिभिरमोभिरम्बहं त्रयीमयीं त्रिभुवनमातरं प्राशयाः।